विद्यारण्यमुनिना प्रणीतं भाष्यम् अपि अध्येष्यामः। अत्र तु आगमप्रधानत्वात् गायत्र्याः तु गायत्र्यादि जपे कस्य अधिकारः द्विजानां। ते द्विजा के खलु भूदेवा ब्राह्मणा नरपतयः क्षत्रियादयः तृतीयः वर्णः वैश्यः। एतेषामेव द्विजवचने द्विज इति पदेन येषां ग्रहणं भवति जप्यस्यादिः परलोकसिद्धिकामैः। तस्य पारमार्थिकत्वात् यः ब्राह्मणादिभिः वर्णेभिः गायत्र्या जपः क्रियते। आदित्यनेन अन्येषामपि ब्राह्मण क्षत्रिय वैश्यानां ग्रहणं भवति। तेषां शुद्धकुलद्वयोत्तमः सामारभ्य तन्तुक्रियाम् तारव्याहरिति संयुता सह शिरो गायत्र्युपास्या परा। तेषां शुद्धकुलद्वयोत्थ मातृकुलात् पितृकुलात् कुलोत्थ महसाम् आरभ्य तन्तुक्रिया। ते क्वचित् त्रिशुक्लापि भवति, मातृकुलं पितृकुलम् आचार्यकुलम्। और केषाञ्चित् मते केवलं मातृकुलं पितृकुलम् एभ्यः एतान् आरभ्य तन्तुक्रियाम् अर्थात् उपवीदादिधारणं विधाय तारव्याहृति संयुताः कीदृशं तार ओङ्कारः व्याहृतयः सप्तव्याहृतयः सह शिरो गायत्र्युपास्या परा। येषां सन्ध्योपासनया जपेन च त्रैवर्णिकैः गायत्र्याः उपासना क्रियते। स्वाध्याय भेदैरपि प्राणायाम विधानतो मतिमतां ध्यानैस्तथा नित्यतः। तांत्रिक मंत्रानंतरम वैदिक मंत्रान् वदन् वेदसार रूपिण्या गायत्र्या विधानं प्रथमतः प्रतिपादयन् तदवाच्य देवतायाः तत्त्वमाह अथाखिल इति। गायत्र्याः विधानम् अथ शब्दः तांत्रिकानन्तर्यार्थः। ये वेदादिषु त्रैवर्णिकत्र एतावता तांत्रिकेषु वर्णे मंत्रेषु सर्वेषाम् अधिकारः, किन्तु त्रैवर्णिकानामेव गायत्र्याम् अधिकारः। त्रैवर्णिकेषु अपि येषां सन्तति मातृकुलात् पितृकुलात् वा साङ्कर्यं न भवति तेषामेव गायत्री मंत्रे अधिकारः। अखिलार्थानुगता शक्तिरेव गायत्री संज्ञा अपि भवेत्। अथ तद्विशेषानपि सह प्रयोगान् साङ्गान् प्रवदाम् इत्यन्वयः। प्रवदामि इत्यन्वयः। अखिलार्थानुगता शक्तिरेव गायत्री संज्ञा अपि भवेत्। शक्तिरेव गायत्री शक्तिरेव मन्यते। तत्र देवी भागवते प्रोक्तं सर्वे द्विजा शाक्ताः प्रोक्ता न शैवा न च वैष्णवाः। गायत्र्याः अधिदेवतायाः उपासनया सर्वेऽपि द्विजातयः शैवाः उच्यन्ते। अथ तद्विशेषानपि सप्रयोगान् साङ्गान् प्रवदामि इति अन्वयः। त्रिसप्तव्याहृति दश व्याहृति दश द्वादश प्रणव शक्ति श्री बीजादियुक्ता गायत्र्या विशेषार्थः। एकस्तु सामान्या गायत्री भवति, अपरा त्रिसप्त व्याहृति। त्रिः सप्त व्याहृति दश द्वादश प्रणवः। दशवारम् आदौ त्रिवारं तदनन्तरम् ओं भुवः ओं स्वः ओं महः ओं जनः ओं तपः ओं सत्यम् एवं भवति। कति सप्तव्याहृतीनां पूर्वं सप्तवारम् ओम् इति नियुज्य सप्तव्याहृतयः भवन्ति। गायत्र्या एकैकस्य पादस्य पूर्वम् एकैकम् ओं ओं प्रणवं नियुज्य कति भवन्ति आहत्य दश प्रणवः। एका भवति दश प्रणवाति द्वितीया भवति द्वादश प्रणवः। तो तत्र आपो ज्योतिरसोमृतम् इत्यादि भूर्वस्वरोम् इति एकः उपरि सर्वादौ प्रणवः ओम् इति उच्चार्य भवन्ति द्वादश प्रणवात्मिका गायत्री। श्रीबीजादियुक्ता गायत्र्या श्रीबीजादियुक्ता गायत्री भवति यदि सर्वान्ते श्रीबीजं नियुज्यते। प्रथमपादस्य आदौ ऐं बीजं, द्वितीयपादस्य आदौ ह्रीं बीजं, तृतीयस्य आदौ श्रीं बीजम् इति त्रितारी गायत्री भवति। प्रथमस्य आदौ ऐं बीजं, द्वितीयस्य आदौ क्लीं बीजं, तृतीयस्य आदौ सौ बीजम् इति नियुज्य भवति पाला गायत्री। एवं गायत्र्याः विशेषशब्दार्थाः भवन्ति।
अखिलार्धानुगताय एकरूपिण्याः शक्तेः कथं चतुर्विंशत्यक्षरात्मकगायत्रात्मकत्वम् इत्याशङ्क्य शक्तेरपि चतुर्विंशति तत्त्वात्मता चतुर्विंशतिसङ्ख्यायोगात् इति वदन् गायत्र्याक्षरैः सार्धं तत्त्वन्यासं सूचयति। इदानीं गायत्र्याः तत्त्वार्धवर्णात्मिका इति उक्ते तत्त्वार्धवर्णात्मिकाया गायत्र्याः तत्त्वेभ्यः समन्वयः कथं भवति तद् ज्ञापयितुम् अग्रे अस्य प्रकरणं चलति। द्विवेदी सन्ति किम्? भवान् 8वें श्लोकं पद वर्तां वर्ते श्लोकं पद किञ्चित् तद् नाम लिङ् इति पदवाच्यः सती इति नामधेयाय प्रेष्यते। तस्य महिलादयः अपि सन्धातुम् इच्छति स्म, तेषां कृते लिङ्क् प्रेष्यते। असौ सूच्यते कथं करणीयम् इति शिवं मुनिः न जानाति। अच्छा दिशं दिशं वदामीति प्रतिज्ञातं विशेषमाह तारावयः अनवर्थकत्वं साधयति जपादौ अधिकार नियमः। गायत्री जपे अधिकारः कस्य यथावत् इति उपनयनादिपूर्वकम् इत्यर्थः। आदि इत्यनेन व्रतबन्ध मौजीबन्धन व्रतबन्ध वेदारम्भ इत्येषां ग्रहणं भवति। द्विजशब्देन रूढिमाश्रित्य न ब्राह्मणमात्रं गय्यते इत्याह भूदेवा। द्विजशब्देन तत्र द्विजः भवति विहित यथा वैश्यादीनामपि क्षत्रियवैश्यादीनामपि संस्कारे अधिकारः तद्वत् द्विजशब्देन अत्र अस्मिन् प्रकरणे केवलं ब्राह्मणानां ग्रहणं न भवति। अत एव भूदेवा नृपः नृपजातः और तृतीयः वैश्यः त्रिस्त्रीणां सवर्णानाम् अस्मिन् अधिकारः। द्विजेषु अपि शुद्धानाम् एव अधिकार इत्याह। द्विजेषु अपि बहुविधा द्विजा भवन्ति, संकीर्णा अपि भवन्ति। तत्र ये सर्वेपि येषां वेदी और वेदः त्रिपुरुष परम्परातः विच्छिन्ना ते दुर्ब्राह्मणाः सन्ति। यस्य वेदी विच्छिन्ना त्रिपुरुष परम्परातः यस्य पितामहेन कदानीमपि होमः न कृतं, येन यस्य पितृणा न कृतं, येन स्वयं न कृतं, तस्य वेदी विच्छिन्ना मन्यते। यस्य वेदः यस्य पितामहेन पितृणा और प्रपितृणा वेदाध्ययनं न कृतं तत्र तेपि अत्र अनधिकृताः। केवलं शुद्धानाम् एव तत्र अधिकारः। दुर्ब्राह्मणानां शुद्धानाम् अपि उपनीतानाम् एव अधिकारः। गायत्री मंत्रे शुद्धेषु अपि ये उपनीताः तेषाम् एव अधिकारः उपासना प्रकारम् आरभ्य। योजि गायत्र्याः जपः तथैव न क्रियते, सन्ध्यापूर्वकम् एव क्रियते। यथा गायनादिकम् इदानीं क्रियते गायनपूर्वकं तत् न वेदम्। आदौ तारः प्रकृतिविकृतिः प्रोत्थितौ सौ च मूलात्। आदौ तारः ओंकारः प्रकृतिविकृतिः प्रोत्थितौ सौ च मूलात् मूलाधाराद् मूल मूलाधारादाराद् अलिवितरु अलिविरुति लाविश्य सौषुमनमार्गं शाद्यै आद्यै शान्ताौ विधिभिरनुगो मात्रया सप्तभेदै शुद्धो मूर्धा वधिपरिगतः शाश्वतोऽन्तर्बहिश्च प्रकाशितादौ प्रणवप्रपञ्चता निगद्यते व्याहृति सप्तकं पुनः सभूर्भुवः स्वश्चमहो जनस्तपः समन्वितं सत्यमिति क्रमेण। शुद्ध इति युक्ते शुद्धः भवति मातृतः पितृतः आचार्यतः शुद्धः।
यस्य यः मातृतः शुद्धः आचार्यतः शुद्धः मातृतः शुद्धः आचार्यतः और पितृतः वा शुद्धः नास्ति तस्य स उपनीतः सन्नपि गायत्र्यां नाधिक्रियते। यद्वा किञ्चित् गायत्री सारमात्रं तत्र केवलं तस्य निर्वाहमात्रं भवति। यतोहि अनुपनीतस्य पितुः दण्ड्यत्वं भवति। अतैव पितुः दण्ड्यत्वव्यावर्धनाय तस्य केवलं निर्वाहमात्राय उपनयनादिकं भवति, किन्तु गायत्र्याः उपदेशः तस्मै अपि क्रियते। भवति कुष्टिनः और उन्मत्ताः क्लीवाः और मूका बधिराः एतेषाम् अधिकारः न भवति। तो अस्य ध्यानं गायत्र्या भवति आदौ तारः मूलाधारात् तार प्रणवस्य तदनन्तरम् अनाहक ध्वनिः भवति। कथम् अलिविरुतिः यथा भ्रमराणां गुञ्जारः भवति तथा सुषुम्नमार्गम् आविश्य अस्य गुञ्जारं भ्रमणानां गुञ्जायमानम् अलिरुतं शृण्वन् सुषुम्नामार्गम् अवलम्ब्य उपरि गम्यते। आद्यै शान्तावधिविरनुगोः अकारम् आरभ्य 12 मात्रा सप्त पर्यन्तं शान्तावधिभिरनुगो मात्रया सप्तभेदै सप्तमात्रा अकारम् आरभ्य अकारः उकारः मकारः अर्धवेन्दु नादः कला नादान्त कला शक्ति व्यापिनी उन्मनी। ये तो अत्र दशकला जाता तत्र नादनादान्तयोः एकस्मिन्नेव अन्तर्भावः शक्तिव्यापिनी इत्यनयोः एकस्मिन्नेव अन्तर्भावः एवं भवति सप्त मात्राः। शुद्धो मूर्धावधिपरिगतः शाश्वतोऽन्तर्बहिश्च प्रकाशितादो प्रणवप्रपञ्चता निगद्यते व्याहृति सप्तकं पुनः सभूर्भुवः स्वश्च महो जनस्तपः समन्वितं सत्यमिति क्रमेण। आदौ प्रणवप्रपञ्चता गायत्रीवेदानां सारः त्रिपदी एकैकस्य त्रिपद्याः एकैकस्य वेदस्य एकैकस्मिन् गायत्र्याः पदे अन्तर्भावः भवति। गायत्र्या एकैकस्य पदस्य व्याहृतिषु अन्तर्भावः भवति। सप्तव्याहृतीनां सप्त अवयवप्रणवे अन्तर्भावः भवति। अत एव प्रणवप्रपञ्चता इति गायत्र्या लिखितम्। निगद्यते व्याहृति सप्तकं पुनः। अत्र सप्तकः सप्तव्याहृतीनां क्रमः अग्रे वक्ष्यति। भूपदाद्या व्याहृतयो भूशब्द इति वर्तते। तत्पदं सदति प्रोक्तं सन्मात्रत्वात् तु भू परतः। अस्य ध्यानार्थं सविशेषाय गायत्र्याः अर्थं वदन् प्रणवस्य भूपदाद्या व्याहृतयो भूशब्दास्तदि वर्तते। तत्पदं सदिति प्रोक्तं सन्मात्रत्वं तु भूरतः। अत्र तैत्तिरीयाणां भूरिति वायं लोका भवति अंशादिकं स्वइति वासौ लोकः एवं विधो अर्थः आचार्यैः न स्वीकृतः। भूपदात् आद्या व्याहृतयः भूशब्दात् तत्पदं सत् इति भूरिति सत् भुव इति चित् और स्वः भुव इति चित् सन्मात्रत्वात् और भुव इति चित् स्वः इति आनन्दं निर्दिशवर्णीयत्वात्। अत्र ध्यानार्थं सविशेषाय गायत्र्याः अर्थं वदन् प्रणवस्य अर्थं सानुभव साधनं माह आदौ हि। आदौ भवो यस्तारः असौ प्रकृतिविकृतिप्रोत्थितः प्रकृतिः निश्चला परावाग्रूपिणी परप्रणवात्मिका कुण्डलिनी शक्तिः। यद् उपरि प्रकृति विकृति इति पदयोः प्रसङ्गः आगतः। किं नाम प्रकृतिः किं नाम विकृतिः इति अत्र अनुसन्धेयम्। प्रकृतिः निश्चला परावाग्रूपिणी परप्रणवात्मिका। प्रणवः द्विप्रकारे परप्रणवः अपरप्रणवः।
तस्या विकृतिर्विकारः पश्यन्त्यादिरूपः तद्रूपैव प्रोत्थितः अभिव्यक्तः। एवं उच्चारणात् पूर्वं पूर्णसंविदात्मना स्थितस्य परप्रणवस्य किञ्चित् बहिर्मुखः सन् तो परप्रणवः भवति यावत् व्याहृत्यादिरूपेण प्रणवस्य स्थूलत्वम् आश्यानं प्रणवेन भवति तावत् परप्रणवः अपरप्रणवः भवति व्याहृत्यादेवच्छिन्नः शब्दब्रह्म। प्रणवः अपरः प्रोक्तः प्रणवश्चापरः स्मृतः प्रणवे नित्ययुक्तस्य न भयं विद्यते क्वचित् इति अथर्वणश्रुतिः। एवं उच्चारणात् पूर्वं पूर्णसंविदात्मना स्थितस्य परप्रणवस्य किञ्चित् बहिर्मुखः सन् स्वातन्त्र्येच्छाज्ञानप्रयत्नशरीरस्पर्श तदन्तर्गत क्रियाज्ञानशक्तिरूप कुरुवक्त्र मनोन्मन्युन्मना समनाव्यापिनी स्पर्शशक्तिनादान्त नादावस्थाः प्राप्तस्य विशेषयत्नरूपनिरोधेनी आत्मना ज्वालाप्रवाह शब्द भेदरूपकालबिन्दु बीजात्मना च उच्चारण समये अभिव्यक्तस्य प्रणवस्य सुषुम्ना प्रवेशक्रमं दर्शयति तेन परानुभव प्रकारं दर्शयितुम् असौ इति। तो असौ अभिव्यक्तः प्रणवः मूलाधारात् आमूलाधारात् उद्गतो य आरः आसमन्तात् स्वप्रभया राति गच्छति इति आरः। ज्योतिर्लिङ्गाकारः मूलाधारे भवति सुषो स्वयंभूलिङ्गः अलिविरुद्धिः तत्र भ्रमरस्य गुञ्जारसदृशं मूलाधारे ध्वनिः श्रूयते अलिविरुतिः सन् सौषुम्नमार्गं प्रविश्य शाश्वतो भवति इत्यन्वयः। सौषुम्नमार्गं प्रविष्टे प्रणवे स्थानविशेषे वाचकरूपाकारादि सप्तभेदानुसन्धानं कर्तव्यम्। वाचकरूपाकार अकारादि सप्तभेदानां प्रणवस्य अनुसंधानं कर्तव्यम् इत्याह आद्यैः शान्तावधिभिः सप्तभेदैरनुगता वाचकभेदानुगतवत् वाच्यभेदानुगमोऽपि ध्यातव्य इत्याह मात्रया। तया च ब्रह्मविष्णुरुद्रेश्वर सदाशिवशक्तिरूपिण्याः अनुगत इत्यर्थः। उक्तवाच्यवाचकभेदे संहारेण शुद्धज्योतिमात्रप्रणवो ध्यातव्य इत्याह शुद्ध इति। मूर्धशब्देन सर्वोत्कृष्टं द्वादशान्तं तत्त्वमुच्यते तत्पर्यन्तं व्यापिन्यादिद्वारेण गत्वा शाश्वतो भवति। तो द्वादश पर्यन्तं तु तत्र उच्चारः अत्र वचोभिः यथा मया अग अग चट अगचट तप यश इत्यादि वर्णानाम् उच्चारणं क्रियते तन्न उच्चारः नाम प्राणशक्त्येः ऊर्ध्वगमनं तद् उच्चारः यावत् भवति ब्रह्मरन्ध्रपर्यन्तं तावत् किञ्चित् यत्नसाध्यं ततः उपरि भवति स्वरसतोऽपि सदैव नदमानः भवति द्वादशान्ते तत्पर्यन्तं व्यापिन्यादिद्वारेण गत्वा शाश्वतो भवति। शाश्वतः नाम तत्र उच्चारणादि गण स्थान प्रयत्नादि विना एव तस्य स्वरसतः उच्चारणं भवति प्रणवस्य। अत्र गायत्री प्रसंगे सप्तव्याहृत्यवयवः प्रणवः स्वीक्रियते। ये वेदाचारेण दक्षिणमार्गेण श्रीचक्रार्चनं कुर्वन्ति तेषामपि सप्तव्याहृदयः भवन्ति दशारचक्रम् आरभ्य और चतुर्दशारचक्रम् आरभ्य दशारद्वय व्यापिनी दशारद्वय और अष्टार त्रिकोण बिंदु इति पर्यन्तं भवति सप्त अवयवः प्रणवः अपरिच्छिन्नत्वेन शाश्वतत्वम् उपपालयति। अन्तः तत्र शाश्वतत्वं कालतः अपरिच्छिन्नत्वम् अनन्तत्वं देशतः अपरिच्छिन्नत्वम् एवं निर्विशेष ब्रह्मार्थत्वं प्रणवस्य उत्तमाधिकारिणां प्रदर्श्य मन्दानां सप्रपञ्चार्थाः प्रकाशितादौ इति तारादिविभक्तान् त्रिगुणासत्याद् आवित्यक्षरार्थः त्रिगुणसत्यादौ इति अक्षरार्थः तारात् ओंकार इत्यनेन विभक्तः त्रिगुण गायत्री तत्र अतीव सरले अर्थे तदिति पदानां सपोगुणः अर्थः
और तत् सवितुः इत्यादि पदयोः इति पदानां भवति। रजोगुणः भर्गोदेव इत्याद्यो योनः इति पदस्य भवति तमोगुण इत्यर्थः। और तुरीयः त्रिगुणातीतः पद तत् योगिभिः एकान्ततः मुमुक्षुभिः उपास्यते। भूतत्वात् कारणत्वात् च भुवः शब्दस्य संगतिः सर्वस्य स्वीरणात् स्वात्म तया च स्वरितीरितम्। महत्वात् च महः शब्दः समीरितः तदेव सर्वजनता तस्मात् तु व्याहरितीरिजनः। या व्याहरणात् सर्वजनेभ्यः अस्य व्याह्रियते सर्वादौ अतैव अस्य व्याहृति इति नाम भवति। तपः नाम ज्ञानतया चैव तापतया स्मृतं। तपः सत्यं परत्वाद् आत्मत्वाद् अनन्तज्ञानतः स्मृतं। एतावता व्याहृतीनां सप्तव्याहृतीनाम् अर्थः आगमपरो अर्थः अत्र न्यस्तः। प्रणवस्य व्याहृतीनाम् अतः सम्बन्धः उच्यते। अकारो भूरुकारस्तो भोमार्णः स्वरीतिः। एवं प्रणवस्य सगुणं निर्गुणं चार्थं विधाय व्याहृतीनाम् अर्थं वदन् भूरित्यस्य अर्थः प्राह। तत्र टीकायामपि विवरणकारमपि एवमेव। तु शब्देन भुव इत्यत्र भू इत्यस्य भूतात्मकत्वम्। अत्र मूले तु इति अकारो भूरुकारस्तु भूमार्णः स्वरीतः। अकारः भू, उकारः भुवः और मकारः स्वः। अत्र तु इति पदेन भुव इत्यत्र भू इत्यस्य भूतात्मकत्वम्। भूः सत्तायां तत्र भूतात्मकत्वात् इत्यस्य जगद्वमनात्मकत्वं। जगतः रमणभरणवमनात्मकत्वं भवनं भौतसृष्टिकृत्यं जगदुपादानात्मकत्वं च स्वीकृत्याः भूतत्वात्। भूतत्वं नित्यसिद्धत्वं पारमार्थिकत्वं च भुवशब्दस्य संगतिरिति। तत्र भूतत्वं नित्यसिद्धत्वात् पारमार्थिकत्वात् भुवः शब्दः एवं प्रणवस्य मात्राभिः यः विधिपूर्वकम् उपनीतः यदि नैष्ठिकः तर्हि सप्तव्याहृत्यवयवः, यदि उपकुर्वाणः तर्हि व्यावृतत्रयोपेतः। एवम् अस्य यः विधिपूर्वकम् अर्थात् प्राणेषु वाचि गायत्र्याः प्रविलापनादि संस्कारोपेतः तेनैव एवं भावनीयम्। अन्येभ्यस्तु निगदेन यथा भवति तथैव तत्र गायत्र्याः तत्र स्वराणामपि अपेक्षा नास्ति। जपादौ स्वरः न प्रयुज्यते। स्वः शब्दस्य स्वर्गसुखात्मकत्वेन आत्मार्थत्वं सुवहनार्थत्वं चादाय सर्वस्येति। महत्त्वं त्रिविधं देशतः कालतो वस्तुतश्च। महस्त्वं चैतन्यं ज्योतिषी इतरच्च तदेव इति ब्रह्मैव इत्यर्थः। तस्मात् व्याहृतिर्जन इति शब्दार्थयोर एकत्वम् अपि युक्तम्। तो सप्तव्याहृतीनाम् अर्थः अधिगतम्। बौवी what did you? जी स्वामी करना। इदानीं तपः तापतया इति तापतया अज्ञानानां निर्मितत्वात् इत्यर्थः। तापतया आदित्यानुगते तु तत् सत्त्वं प्रसिद्धमेव। आदित्यमण्डलान्तर्वर्ती पुरुषस्य वाचकत्वात् तत् आदित्यस्य तापकत्वं भवति। तथैव तपः इति व्याहृतेः अर्थः ऊह्यते। सत्यं परत्वात् अनृतेभ्यः परत्वात्। तो सत्य तपः पर्यन्तं भवति अनृतं। सत्य इति अनृतप्रतियोगित्वात् अनृतेभ्यः परत्वात् सत्यं। तत्कथम् आत्मत्वात्। तो आत्मनि एव सत्ता भवति आत्मनि एव। तो सत् त्यच्चाभवत् उपनिषत्सु वर्तते। सत् नाम पृथिवी अप् तेजः, त्यत् भवति आकाशः वायुः आकाशः। तो एतान् आहत्य भवति सत्यम्।
येषु अन्तर्यामितया व्याप्तः भवति सत्यम् तत्कथमपि अनन्त तत्कथं भवति आत्मत्वात् अनन्तत्वात् च एवं केवलनिर्गुणनिष्ठानां केवलसगुणनिष्ठानां च प्रतिपत्तिप्रकारमभिधाय सगुणद्वारा निर्गुणपर्यन्तं गच्छतां प्रतिपत्तिप्रकारं वदन् प्रणवमात्राभिः व्याहृतीनां सम्बन्ध इत्याहो अकारो भू तत्र अग्रे स्वयं भूहनि अकारः भूकारः भुवः मकारः स्वः ब्रह्म विष्णु रुद्रेश्वर सदाशिव कारण साक्षी साक्षिणो अकारार्थ अकारादि अर्धभूता व्याहृतिभिरपि ध्येया इत्यर्थः ये कारण इति पुनः प्रथमे अध्याये उपोद्घाते यद् लिखितं ब्रह्मा विष्णु रुद्र सदाशिव और कारण इति भवति ब्रह्म विष्णु रुद्र सदाशिव ईश्वरः कारणः ईश्वर सदाशिवत्र व्यत्यासः भवति सदाशिवानन्तरं कारणं भवति तत्र कारणः ईश्वरस्थानीयः कारणः कारण साक्षी साक्षिणो आधारार्थ होता है बिंदुर्महस्तथा नादो जनशक्तिस्तपस्मृतम् शांतं सत्यमिति प्रोक्तं यत्स्यात् परतरं पदं प्रणवस्य व्याहृतीनां गायत्र्यैक्यमथोच्यते अत्रापि तत्पदं पूर्वं प्रोक्तं तदनुवर्ण्यते तद्वितीयैकवचनं वनेन अखिलवस्तुनः सृष्ट्यादिकारणं तेजोरूपम् आदित्यमण्डले अविध्येयं सदानन्दं परं ब्रह्मा विधीयते तत्पदं तत्पद इत्यस्य अर्थः तद् द्वितीयैकवचनम् अनेन अखिलवस्तुनः सृष्ट्यादिकारणं तत्र श्रूयि प्राणिप्रसवे इत्यनेनपि सर्वेषामेव प्राणिजातानां प्रसवत्वात् प्राणिनां तत्र सर्वेषामेव प्राणिनाम् उत्पादकत्वात् तत्पदस्य एवं विधो अर्थः अत्र दीयते तद्वितीयैकवचनम् अनेन अखिलवस्तुनः सृष्ट्यादिकारणं तेजोरूपम् आदित्यमण्डले अविध्येयं सदानन्दं परं ब्रह्मा विधीयते धीमहि अविध्येय यत्तत् सवितु इत्युक्तं षष्ट्येकवचनात्मकं धातोरिह विनिष्पन्नं प्राणिप्रसववाचकात् सर्वासां प्राणिजातीनाम् इति प्रसवितुः सदा वरेण्यं वर्णीयत्वात् सेवनीयतया तथा भजनीयतया सर्वे प्रार्थनीयतया स्मृतम् व्याहृतिभिरपि ध्येया इत्यर्थः एवं बहिःप्रणवव्याहृतिपक्षम् अविधाय अन्तःप्रणवव्याहृतिपक्षम् आश्रित्य प्रणवादि अर्थ कथनाय उपक्रमते प्रणवस्य इति त्रिमात्रः इदानीं बहिःप्रणवव्याहृतिपक्षम् एतावता व्याख्यातम् इदानीम् अन्तःप्रणवस्य द्विप्रकारः एकः भवति स्वयं ओंकारः एकः भवति अवदः अपरः भवति सवदः सवदः प्रणवः एतावता व्याख्यातम् अवदः प्रणवः यः विना तत्र स्वरसतोपि उच्चारणं विना एव सर्वेषाम् अन्तःकरणे नदति तस्य इदानीं व्याख्यानं भवति सर्वासां प्राणिजातीनाम् इति प्रसवितुः एवं बहिःप्रणवव्याहृतिपक्षम् अविधाय अन्तःप्रणवव्याहृतिपक्षम् आश्रित्य प्रणवादि प्रणवादि अर्थकथनाय उपक्रमते प्रणवस्त्रिमात्रः व्याहृतयः तिस्रः तेषां गायत्री एकम् ओं भूर्भुवस्वस्तत्सवितुर्वरेण्यम् इति प्रकारेण अथवा ओं अम्भुः तत्सवितुर्वरेण्यम् ओं भुवः मरुदयस्य धीमहि ओं मम स्वः धियो न प्रचोदयात् इत्येकां स्वरूपतो अर्थत उच्यत इति तो ये स्वरूपता अर्थतः अपि अभ्यन्तरगायत्र्याः सूक्ष्मरूपम् एवम् अपि भवति तत्र सर्वत्र प्रणवं सर्वादौ प्रणवं प्रणवस्य उच्चारणं न क्रियते एकैकायाः मात्रायाः अकारं तत्सवितुर्वरेण्यम् उकारः भुवः और मकारः स्वः एवं भवति अस्य प्रणव व्याहृति गायत्री व्याहृतयः प्रणव संन्यासपक्षे गायत्र्याः व्याहृतिषु व्याहृतीनां प्रणवे प्रणवस्य नादे अन्तर्भावः क्रियते यतिभ्यः
अभिनाध्येयवाचकत्वेन द्वितीयैकवचनम् उपपादयति अनेन इति आदित्यमण्डलम् इत्युपलक्षणं कारणमण्डलस्यापि। धियो य इत्यत्र यतशब्देन चास्य सम्बन्ध इत्याह यत्त इति द्वितीयं पादं व्याचष्टते तत् सवितुरिति शोङ् प्राणिप्रसव इति धातुः। इति प्रसवितुर्यस्मात् सङ्कोचः सङ्कोचकं नास्ति। यः कार्यः कार्यः कारणं कार्यम् अधिशेरति अतएव कारणे व्याप्तस्य कार्ये व्याप्तस्य कारणस्य संकोचं नास्ति। संकोचकत्वं न भवति कारणस्य कार्यस्य कार्यस्य कारणस्य संकोचकत्वं न भवति तस्मात् सर्वप्रसविता परमेश्वरो अस्य इत्यर्थः इति तात्पर्यकथनम् एतत्। पुरा अंतः गायत्री बहि गायत्र्या बहिष्टं रूपम् अंतः रूपं सूक्ष्मरूपं तदनन्तरं तात्पर्यदिशा गायत्र्याः अर्थादिवः अत्र क्रियते। परमपुरुषार्थरूपत्वाद् वर्णीयत्वम् असेवितस्य वर्णा योगात्। परमपुरुषार्थरूपत्वाद् वर्णीयत्वं तत्र वर्णं तत्र सेवनीयत्वम् अपि अस्य अस्ति एव। सेव्यते जनैः उपासकैः योगिभिः इति वरेण्यत्वम्। पूजाविलक्षणभजनेन विना सेवा योगात्। तो सेवा पूजा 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 इत्यादिवदौ सेवनं क्रियते विना सेवा योगात्। भजनीयत्वम् अप्यस्ति। प्रार्थनया विना पूजादिलक्षण भजनस्य अप्ययोगात् तदर्थं सर्वैः प्रार्थनीयत्वम् अपि अस्ति अस्य। तो एवं वर्णीयत्वस्य द्विप्रकारो अर्थः अत्र प्रोक्तम्। एकस्तु स्वरूपतो अर्थतः अपि। पूर्वस्यष्टाक्षरस्यैवं व्याहृतिर्भूरिति स्मृता। अष्टाक्षरस्य पूर्वस्य अर्थात् गायत्र्याः प्रथमाष्टाक्षरस्य व्याहृतिः भू भवति। तो भू नाम पापस्य भर्जनात् भर्गः। भर्गः पापस्य भर्जनात् भर्गः भक्तिस्निग्धतया होता। देवस्य वृष्टिदानादि गुणयुक्तस्य निर्दशः। प्रभूतेन प्रकाशेन दीप्यमानस्य वै तथा ध्येयचिन्तायां मतो धातुर्निष्पन्नं धीमहीप्यदः। निगमाद्येन दिव्येन विद्यारूपेण चक्षुषा दृश्यो हिरण्मयो देवो आदित्येनित्यसंस्थितः। निगमाद्येन निगमस्य वचोभिः य एषो अन्तरादित्ये पुरुषः हिरण्मयः यद्वा उपनिषत्सु वा प्रणघाग्रात् तपति। तो एभ्यः हिरण्मयः देवः आदित्येनित्यसंस्थितः। हीनतारहितं तेजो तत्र तस्य तेजे क्वचित् म्लानः तत्र न्यूनता न भवति। हिरण्मयः यः सूक्ष्मः सोऽहमित्येवं संहितायाः अन्तिमः मन्त्रः वर्तते। अन्तिमे अध्याये वर्तते। पूषन्नेके पूषन्नेकर्षे यमसूर्यप्राजापत्यव्यूहरश्मीन् समूह तेजो यत्ते रूपं कल्याणतमं तत्ते पश्यामि यो सावसौ आदित्ये पुरुषः सोऽहमस्मि। तो हिरण्मयो देवादित्ये नित्यसंस्थितः। यः सूक्ष्मः सोऽहमित्येवं चिन्तयामः सदैव तु द्वितीयष्टाक्षरस्यैवं व्याहृतिर्भो एतावता प्रथमष्टाक्षरस्य अर्थः प्रतिपादितः। द्वितीयस्य भर्गोदेवस्य इत्यादीनां व्याहृतिर्भुवः। धियो बुद्धिः मनोरस्य छान्दस्तत्वात् य ईरितः। कृतश्च लिङ्गव्यत्यासः सूत्रात् सुपतिङ्गुपग्रहात्। तत्र बुद्धिः इनः अत्र यत् इति भवितव्यं। यत् इति स्थाने यः लिङ्गव्यत्यासेन जातम्। तत्र लिङ्गव्यत्यासः कथं भवति? लिङ्गव्यत्यासः तत्र एकः ये वर्तते उपग्रहलिङ्गनराणां कलहलस्वरकर्तृयङ्गां च व्यत्ययमिच्छति शास्त्रकृत् येषां सोऽपि च सिद्ध्यति बाहुल्येन इति वचनात्। बाहुलकं बहुलं छन्दसि व्यत्ययं बहुलो छन्दसि तत्र आर्षत्वात् और अन्यथा अपि अस्य यः
धियो यो नः यः इति पदं पुल्लिङ्गं यत् इति स्थाने यः इति व्याकरणशास्त्रसम्मतम् अपि वर्तते। अन्यथा तु विद्यो बहुलं छन्दसि इति कृत्वा एव सर्वं सिद्ध्यति। तर्हि कथं भगवन् रामसलाई महाभाग रामचंद्र महाभाग एवं अन्यथा तु धियो यो धियः यत् नः प्रचोदयात् यत् इति पदं स्यात्। एवम् आचार्य किन्तु तत्र पुरुषत्वेन परब्रह्मणा आत्मनत्वे आत्मत्वेन गृह्यमाणत्वात् कदाचित् पुल्लिङ्गत्वं तत्र अत्र सूत्रम् अपि दत्तम्। एव छन्दसि तु लिङ्गव्यत्यासादिकं सम्भवति इत्यत्र प्रमाणम्। कृतश्च सुप्तिङ्ग उपग्रहलिङ्गनराणां कलहलसुरकर्तृयङ्गां च व्यत्ययमिच्छति शास्त्रकृत् येषां सोऽपि च सिद्ध्यति बाहुल्येन इति वचनात् यत् इति स्थाने यः इति अपि समीचीनम्। बहुलं छन्दसि सप्तवारं पठितम् आचार्य बहुलं छन्दसि यत्तु तेजो निरुपमं सर्ववेददेवमयात्मकं भजतां पापनाशस्य हेतुभूतं विहुच्यते। तेजः तत्र भर्ग इत्यस्य प्रकाश इत्यर्थः और क्वचित् अन्यत्र भर्गविद्या तत्कार्ययो भर्जनात् इति तु अन्यत्र गायत्री भाष्यावसरे भगवता भाष्यकारेण अस्य टिप्पणी अपि वर्तते अस्य विद्यारण्यमुनीश्वरस्य। तत्र भर्ग इत्यस्य विद्या तत्कार्ययो भर्जनात् भर्गः भर्ग टु भ्रजस्कपाके इति धातुः तत्र स्वीकृतम्। भजतां पापनाशाय हेतुभूतमिहोच्यते। षष्ठ्यसौ युष्मदस्मदोः तस्माद् अस्माकम् इत्यर्थः प्रार्थनायां प्रचोदयात्। अस्माकं युष्मदस्मदोः षष्ठी प्रार्थनायां प्रचोदयात्। तृतीय प्रचोदयात् इति आशीर्लिङ्गं वर्तते। विधिलिङ्गं विधिलिङ्गम् आशीर्लिङ्गम् आशीर्लिङ्गमेव स्यात् आशीर्लिङ्गम् तृतीय अष्टाक्षरस्यापि व्याहृतिः स्वरिदीरिता स्वः इति रीता। तृतीय अष्टाक्षर प्रथमाष्टाक्षरस्य अकारः द्वितीयस्य भोज व्याहृति द्वितीयाष्टाक्षरस्य भुव व्याहृति उकारः तृतीयस्य स्वः व्याहृति और मकारः षडक्षराश्चत्वारस्य चतुर्विंशत्यक्षराः एवम् आहत्य चतुर्विंशत्यक्षरात्मिका गायत्री भवति। तं भूतं यदेतस्य देवस्य सवितुर्विभोः वरेण्यं भजतां पाप विनाशनकरं परम् मार्गोस्माभिरभिख्यातं धियस्तन्नः प्रचोदयात्। उक्तमेव तत्र गायत्री पुनस्तच्छिर उच्यते। शिरः शरीर गायत्र्याः शिरः किम्? गायत्र्याः शिरः किं भवति? आपो ज्योतिरसो मृतं ब्रह्म भूरुः स्वरम्। उक्तमेव तत्र गायत्री गायत्र्याः प्रतिपादनं जातम्। इदानीं गायत्र्याः शिरः आपो ज्योतिरस इति सोमाग्न्यौ तेज उच्यते। तदात्मकं जगत् सर्वं रसस्तेजोत्वयं युतम् अवृतं तदनाशित्वात् बहुत्वात् ब्रह्म उच्यते। यदा यदानन्दात्मकं ब्रह्म सत्यज्ञानादिलक्षणं तद्भूर्वस्वरित्य इत्युक्तं सोऽहम् इति ओम् उदाहरितम्। वापो ज्योति रसोमृतं ब्रह्म भूरुः स्वरोम्। तत्र स्वरोम् इति छान्दसत्वात् हकारस्य क्वचित् लोपः जातः। स्वरोम् इति स्वरो अहं स्वरः अहम् अस्मि इति स्वात्माभेदेन ब्रह्मणः अभ्युपगमकः भवति गायत्र्याः शिरोभागः। तो गायत्री शिरसः अध्ययनं श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थावभासिने। प्रणम्यन्ते स्वामी चरण नारायण नारायण। अपरलते संपदा कोर्स प्राण नमन नारायण नम्यन्ते पावजन